महोदय, अहमन्ते आगच्छामि वा? आगच्छ। भवती क्रियाशारी विभागस्य शिक्षिका अस्ति वा? आम्, अहमस्य विभागस्य शिक्षिका अस्मि। सुप्रभात गुरुवर्य, मम नाम तनया। अहं प्रथमवर्षस्य कृते नूतनं प्रवेशं गृहीतवती। अहम् अस्य विभागस्य विषये ज्ञातुम् इच्छामि। शरीरक्रियाविज्ञान इति शरीरस्य सामान्यकार्यस्य अध्ययनार्थं महत्त्वपूर्ण। अस्मिन् विभागे प्रतिकृतयः, संस्थाः, कोष्टकानि सन्ति। अत्र कः विभागप्रमुखः अस्ति? अत्र अस्माकं महाविद्यालयस्य प्राचार्य वैद्य अमित पेटकर, सहयोगी अध्यापिका वैद्य अश्विनी पाटील, सहायक अध्यापिका वैद्य श्रद्धा कोळी च भवन्ति। मम छात्रा अस्य विभागस्य विषये व्याख्यासन्ति। आम् आचार्य, 29तमे दिनाङ्के कक्षाः आरभ्यते इति सूचना। आम्, 9:30 इति समये कक्षा भविष्यति। महोदय, वयम् अधुना आगच्छामः। धन्यवादः। भवता पर्याप्तं सूचना प्राप्तम् इति मम आशा अस्ति। धन्यवादः महोदय, यत् भवती अस्मान् स्वस्य बहुमूल्यं समयं दत्तवती। एताः प्रतिकृतयः सन्ति वा? एते हृदयम्, उदरं, फुफ्फुसं, यकृत, वृक्क, पक्वाशयः च एतेषां प्रतिकृतयः सन्ति। एतत् सूक्ष्मदर्शकः अस्ति। सूक्ष्मदर्शकस्य उपयोगेन सूक्ष्मवस्तूनां कोशिकानाम् अपि अवलोकनं कर्तुं शक्यते। एतत् जैविकघटिका अस्ति। जैविकघटिका एव रक्तदाबः, चयापचयः इत्यादीनां शरीरस्य लयानां नियन्त्रणं करोति। आयुर्वेदस्य मुख्यानि अवयवानि दोषधातुमलाः च सन्ति। तत् सर्वमग्रे अभ्यासक्रमे पठिष्यामः। वात पित्त कफः त्रीणि दोषाः सन्ति, तथैव सप्तधातु त्रीणि मलानि च। एते त्रिदोषाणां कोष्टकानि सन्ति। वातः, पित्तः, कफः आयुर्वेदे त्रिदोषाः इति कथ्यते। जन्मतः मृत्युपर्यन्तं मनुष्यस्य एक एव प्रकृतिः अस्ति। एषः न्यूबारकक्षा अस्ति। श्वेतकोशिकानां रक्तकोशिकानां च गणनाय न्यूबारकक्षस्य उपयोगः भवति। अस्मिन् प्रवृत्त्यां शरीरस्य विविधाः प्रणाल्यः दृश्यन्ते। एतत् लसिकाविज्ञानम् अस्ति। एषा हृदयसंस्था अस्ति। एषा स्नायुसंस्था अस्ति। एषा कंकालसंस्था अस्ति।